नमस्ते, मम नाम वन्दना आशा। संस्कृतभाषायाः महत्त्वं। संस्कृतभाषा अतीव प्राचीनतमा भाषा। न केवलं भारतदेशस्य, विश्वस्य अपि प्राचीनतमा भाषा। न केवलं प्राचीनतमा, समृद्धा भाषा एव अपि अस्ति। भारतीयसभ्यतायाः स्रोतः अपि अस्ति। भारतदेशस्य सर्वेषां भाषाणां जननी संस्कृतं। भा अस्माकं अस्माकं प्राचीनतम ज्ञानं संस्कृते एव स्थितः। अस्माकम् अमूल्यप्राचीनग्रन्थाः, वेदाः, उपनिषदः, शास्त्राणि इत्यादीनां भाषा संस्कृतं ते सर्वे ज्ञानस्य भण्डारः अपि अस्ति। ते सर्वे ज्ञानस्य भण्डाराः सन्ति। संस्कृतभाषायां न केवलं ज्ञानस्य भण्डारः अस्ति, संस्कारसिञ्चनं कृते अपि तस्याः महत्त्वपूर्णभूमिका अस्ति। बालकस्य सम्पूर्णसर्वाङ्गीविकासकृते, तस्य चारित्र्यघडतरं कृते अपि संस्कृतस्य भूमिका बहु महत्त्वपूर्णा इति अद्यतनकाले वैज्ञानिकाः संशोधनं कृत्वा कथयन्ति। यदि कोऽपि भारतदेशस्य तस्य सभ्यतायाः विषये ज्ञातुं सम्यक्तया ज्ञातुम् इच्छन्ति, तर्हि संस्कृतस्य ज्ञानम् अति आवश्यकम्। ईदृशी भाषां यदि वयं विस्मरामः, तर्हि निश्चयेन अस्माकं संस्कृतेः निर्मूलनं भविष्यति। वयं ईदृशी संस्कृतभाषां संरक्षितुं तस्याः संवर्धनं कर्तुं वयं सर्वे उत्तमं प्रयत्नं करणीयम् इति अस्माकं दायित्वम् अस्ति, कर्तव्यम् अपि अस्ति। धन्यवादः।